orders. अथ द्वादशोऽध्यायः भस्म धारण न करने पर दोष का वर्णन। श्री नारायण उवाच देवर्षे शृणु तत्सर्वं भस्म दुर्जलनं फलं सरस्याविधानं च सर्वकामफलप्रदं कपिलाय सकृत् स्वच्छं गृहीत्वा गगने पतत् न क्लनं नापि कठिनं न दुर्गन्धं न चोषितम् उपरि यथा परित्यज्य गृहीयात् पतितं यदे पिण्डीकृत्य शिवाज्ञातो तक्षीपेन मूलमन्त्रिताम् आदाय वाससाच्छाद्य भस्माधाने विनिक्षपेत् सकृते सुदृढे शुद्धे क्षालिते प्रोक्षिते शुभे विन्यस्य मन्त्रे मन्त्रेण पात्रे भस्म विनिक्षिपेत् तेजसं धारवं चाथ मृणमयं चेलमेव च अन्यद्वा शोभनं शुद्धं भस्माधारं प्रकल्पयेत् क्षोमे चेवातिशुद्धे च धनवद्भस्म निक्षिपेत् प्रस्थितो भस्म गृहीणाय स्वयं चानुचरोऽपि वा न चायुत्करे तद्यान् चाशुचितले क्षिपेत् न संस्पृशत्तु नीचाङ्गे न क्षिपेन्न लङ्घयेत् तस्माद्भसितमादाय विनियुञ्जेत मन्त्रितं विभूति धारण विधे स्मृते प्रोक्तो मयेरितः यदीयाचरणेनैव शिवतुल्यो न संशयः सेवे सम्पादितं भस्म वेदिके शिवसन्निधो भक्त्या परमया ग्राह्यं प्रार्थयित्वा तु पूजयेत् तन्त्रोक्तवर्त्मना सिद्धं भस्मतान्त्रिकपूजकै यत्र कुत्रापि दत्तं चेत् तद्ग्राह्यं नैव वेदिके शूद्रे कापलिके वाथ पाखण्डेरपरेस्तु तत् त्रिपुण्डं धारयेद्भक्त्या मनसापि न लङ्घयेत् श्रुत्वा विधीयते यस्मात् त्यागी पतितो भवेत् त्रिपुण्डधारणं भक्त्या तथा देहावगुण्ठनम् द्विजाकुर्यादिमन्त्रेण तत्यागी पतितो भवेत् उद्दोलनं त्रिपुण्डं च भक्त्या नैवाचरन्ति ये तेषां नास्ति विनिर्मोक्षा संसारजन्मकोटिभिः येन भस्मोक्तमार्गेण धृतं न मुनिपुङ्गव तस्य विद्धि मुने जन्म निष्फलं सोकरं यथा येषां वपुमनुष्याणां त्रिपुण्डेण विनस्थितं शमशानसदृशं तस्यान् प्रेक्षं पुण्यकृज्जने दिग्भस्मरहितं भालं दिग्रामाम शिवालयं दिगग्ने सार्चनं जन्म दिग्विद्याम शिवां श्रयं त्रिपुण्डं ये विनिन्दन्ते निन्दन्ते शिवमेव ते धारयन्ति च ये भक्त्या धारयन्ते तमेव ते यथा कृशानुरहितो भूधरो न विराजते अशेषसाधनेऽप्येवं भस्महीनं शिवार्चनम् उद्वालनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये ते पूर्वाचरितं सर्वं विपरीतं भवेत्तपे भस्मना वेदमन्त्रेण त्रिपुण्डस्य च धारणं विना वेदोचिताचारं स्मृतस्यानर्थकारणं कृतं स्यात् कृतं तेन श्रुतमप्याश्रुतं भवेत् तपस्वासेन त्रिपुण्डं यो न धारेत् भस्मधारणं त्यक्त्वा मुक्तिमिच्छति यः पुमान् अधीतमनधीतं च त्रिपुण्डं यो न धारयेत् भस्मधारणकं त्यक्त्वा मुक्तिमिच्छति यः पुमान् विषपापेन नित्यत्वं कुरुते यात्मनो हि सः स्रष्टा सृष्टिछलेनाः त्रिपुण्डस्य च धारणं ससर्ज चाललाटं हि त्र्यगूर्ध्वं न वर्तुलं तिर्यग्रेखा प्रदृश्यन्ते ललाटे सर्वदेहिनां तथापि मानवा मूर्खा न कुर्वन्ते त्रिपुण्डकं न तद्ध्यानं न तन्मोक्षं न तज्ज्ञानं न तत्तपः
विना तिर्यक त्रिपुण्डं च विप्रेण यदनुष्ठितं वेदस्याध्यने शूद्रो नाधिकारे यथा भवेत् त्रिपुण्डेन विना विप्रो नाधिकारे शिवार्चने प्रामुखश्चरणो हस्तो प्रक्षाल्याचम्य पूर्ववत् प्राणानायम्य संकल्प्य भस्मस्नानं समाचरेत् आदाय भसितं शुद्धम् अग्निहोत्र समुद्भवम् ईशानेन तु मन्त्रेण स्वमूर्धनि विनिक्षिपेत् तथा आदाय तद्भस्म मुखे च पुरुषेण तु अघोराख्येण हृदये गुह्ये वामावहेन च सद्यो जाता विधानेन भस्मपादद्वये क्षिपेत् सर्वाङ्गं प्रणवेनेव मन्त्रेणोद्धूलनं ततः एतदाग्नेयकं स्नानम् उदितं परमर्षिभिः सर्वकर्म समित्यर्थं कुर्यादादाविदं बुध ततः प्रक्षाल्य हस्तादीन् उपस्पृश्य यथाविधि त्रियक् त्रिपुण्डं विधिना ललाटे हृदये गले पञ्चभिः ब्रह्मभिः वापे कृतेन भसितेन च धृतमेतत् त्रिपुण्डं स्यात् सर्वकर्मसु पावनं सूत्रे अन्त्यजः स्थस्थं न धार्यं भस्म च क्वचित् भस्मना साग्निहोत्रेण लिप्त कर्म समाचरेत् अन्यथा सर्वकर्माणि न फलन्ति कदाचन सत्यं शौचं जपो होम तीर्थं देवादिपूजनं तस्य व्यर्थमिदं सर्वं यस्त्रिपुण्डं न धारयेत् त्रिपुण्डाधिग्विप्रवरो यो रुद्राक्षधरः शुचे सहन्ति रोगदुद्व्याधे दुर्भिक्षा तस्करान् शुचे समाप्नोति परं ब्रह्म यतो नावर्तते पुनः स पङ्क्ति पावन श्राद्धे पूज्यो विप्रेसुरेरपि श्राद्धे यज्ञे जपे होमे वैश्वदेवेसुरार्चने धृत त्रिपुण्डपूतात्मा मृत्युं जयति मानवः धृत त्रिपुण्डपूतात्मा मृत्युं जयति मानवः भस्मधारणमाहात्म्यं भूयोऽपि कथयामि ते ॐ श्रीमद्देवे भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् एकादशस्कन्धे भस्मधारण माहात्म्यवर्णनं नाम द्वादशोऽध्यायः सम्पूर्णम्।